अष्टोत्तरशतनामावली ॐ महाशास्त्रे नमः ॐ विश्वशास्त्रे नमः ॐ लोकशास्त्रे नमः ॐ धर्मशास्त्रे नमः ॐ वेदशास्त्रे नमः ॐ कालशास्त्रे नमः ॐ गजाधिपाय नमः ॐ गजारूढाय नमः ॐ गणाध्यक्षाय नमः ॐ व्याघ्रारूढाय नमः ॐ महाद्युतये नमः ॐ गोप्त्रे नमः ॐ गीर्वाणसंसेव्याय नमः ॐ गतातङ्गाय नमः ॐ गणाग्रण्यै नमः ऋग्वेदरूपाय नमः ॐ नक्षत्राय नमः ॐ चन्द्ररूपाय नमः ॐ बलाहकाय नमः ॐ दूर्वाश्यामाय नमः ॐ महारूपाय नमः ॐ क्रूरदृष्टये नमः ॐ अनामयाय नमः ॐ त्रिनेत्राय नमः ॐ उल्पलकराय नमः ॐ कालहन्त्रे नमः ॐ नराधिपाय नमः ॐ खण्डेन्दुमौलितनयाय नमः ॐ कल्हारकुसुमप्रियाय नमः ॐ मदनाय नमः ॐ माधवसुताय नमः ॐ मन्दारकुसुमार्चिताय नमः ॐ महाबलाय नमः ॐ महोत्साहाय नमः ॐ महापापविनाशनाय नमः ॐ महाशूराय नमः ॐ महाधीराय नमः ॐ महासर्वविभूषणाय नमः ॐ असिहस्ताय नमः ॐ शरधराय नमः ॐ हलहलधरात्मजाय नमः ॐ अर्जुनेशाय नमः ॐ अग्निनयनाय नमः ॐ अनङ्गमधनातुराय नमः ॐ दुष्टग्रहाधिपाय नमः ॐ श्रीदाय नमः ॐ शिष्टरक्षणदीक्षिताय नमः ॐ कस्तूरीतिलकाय नमः ॐ राजशेखराय नमः ॐ राजसत्तमाय नमः ॐ राजराजार्चिताय नमः ॐ विष्णुपुत्राय नमः ॐ वनजनाधिपाय नमः ॐ वर्चस्कराय नमः ॐ वररुचये नमः ॐ वरदाय नमः ॐ वायुवाहनाय नमः ॐ वज्रकायाय नमः ॐ खड्गपाणये नमः ॐ वज्रहस्ताय नमः ॐ बलोद्धताय नमः ॐ त्रिलोकज्ञाय नमः ॐ अतिबलाय नमः ॐ पुष्कलाय नमः ॐ वृत्तपावनाय नमः ॐ पूर्णाधवाय नमः ॐ पुष्कलेशाय नमः ॐ पाशहस्ताय नमः ॐ भयापहाय नमः ॐ फट्काररूपाय नमः ॐ पापघ्नाय नमः ॐ पाषण्ठरुधिराशनाय नमः ॐ पञ्चपाण्डवसन्त्रात्रे नमः ॐ परपञ्चाक्षराश्रिताय नमः ॐ पञ्चवक्त्रसुताय नमः ॐ पूज्याय नमः ॐ पण्डिताय नमः ॐ परमेश्वराय नमः ॐ भवतापप्रशमनाय नमः ॐ भक्ताभीष्टप्रदायकाय नमः ॐ कवये नमः ॐ कवीनामधिपाय नमः ॐ कृपालवे नमः ॐ क्लेशनाशनाय नमः ॐ समाय नमः ॐ अरूपाय नमः ॐ सेनान्ये नमः ॐ भक्तसम्बत्प्रदायकाय नमः ॐ व्याघ्रचर्मधराय नमः ॐ शूलिने नमः ॐ कपालिने नमः ॐ वेणुवादनाय नमः ॐ कम्बुकण्ठाय नमः ॐ कलरवाय नमः ॐ किरीटादिविभूषणाय नमः ॐ धुर्जटये नमः ॐ वीरनिलयाय नमः ॐ वीराय नमः ॐ वीरेन्द्रवन्दिताय नमः ॐ विश्वरूपाय नमः ॐ वृषपतये नमः ॐ विविधार्थफलप्रदाय नमः ॐ दीर्घनासाय नमः ॐ महाबाहवे नमः ॐ चतुर्बाहवे नमः ॐ जटाधराय नमः ॐ सनगादिमुनिश्रेष्ठ स्तुत्याय नमः ॐ हरिहरात्मजाय नमः तत्सत् भूतनाथ सदानन्द सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः भूतनाथ सदानन्द सर्वभूतदया रक्ष रक्ष महाबाहो शास्त्रे <आगँ> तुभ्यं नमो नमः भूतनाथ सदानन्द सर्वभूतदया <आगँ> रक्ष रक्ष महाबाहो शास्त्रे <आज़िने> तुभ्यं नमो नमः